नित्यवैभवशालिने नित्यवैभवदात्रे च श्रीनृसिंहाय मङ्गलम् मङ्गलाशासनवरैर्मठाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः सकृतायास्तु मङ्गलम्। लक्ष्मीनारसिंहस्वामी गोविन्द गोविन्द यादगिरिवास गोविन्द गोविन्द। ॐ अयं मुहूर्तस्तु मुहूर्तोऽस्तु। ॐ नमस्तदते नमस्तदस्पतये नमस्तकीनां पुरोगाणां चक्षुषे नमो दिवे नमः पृथिव्यै सप्रजसभां मे गोपाय ये च सभ्याः सभासदः कामिन्द्रियावदः कुरु सर्वमायुरुपासदा। सर्वेभ्यः श्रीवैष्णवेभ्यो महाभागवतेभ्यो नमः इति नमस्कारं कुर्यात्। अशेषे हे परिषद भवत्पादमूले मया समर्पिता इमां सौवर्णीं दक्षिणां यत्किञ्चिदपि दक्षिणामिव स्वीकृत्य अत्रोपविष्टानाम् एतेषां भगवद्भागवत आचार्याणां सन्निधौ विज्ञापनं मया क्रियते। क्रियमाणं विज्ञापनम् अवधानेन श्रूयताम्। अस्य श्रीमद्भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य पुरुषोत्तमस्य जगद्कुटुम्बिनः जगद्रक्षणार्थम् अवतीर्णस्य श्रीमहालक्ष्मी समेतस्य श्री यादाद्रिनृसिंहस्वामिनः दिव्य तिरुकल्याण महोत्सवाख्य कर्म कर्तुं योग्यता सिद्धिरस्ति अनुगृह्णन्तु भवन्तः। योग्यता सिद्धिरस्तु दैरनगृहीतः वासने उपविश्य ॐ देवीं वाचमदनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सानो मन्त्रे समोर्जन्तुहानादे दुर्वागस्थानवधुस्तुतैतो अयं मुहूर्तस्तु मुहूर्तस्तु ब्रह्मादीनां पूर्वमिन्दिरागृहमेदिनं पाञ्चरात्र प्रभक्तारं वन्दे नारायणं प्रभं भरद्वाजं गमिष्यलं वसिष्ठादिमुनिं वन्दे पाञ्चरात्र प्रवर्तकाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यद्गिरितवक्त्राद्याः पारिषद्याः परश्चदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। आरम्भे पुण्डरीकायताक्षं श्रियःपतिं सिंहचक्राक्षपालिं यो वन्दते तस्य साम्यन्ति दोषान् शुभोत्तरं कर्मफलस्य तस्यात् देवलग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे ते ग्रीवं स्मरामि। योगेश्वर कृष्णो यत्र वाप्तो धनुर्धरः तत्र श्रीर्विजयो भूति ध्रुवाणि निर्मनिर्मम सकल कल्याणाभाजनं यत्र जायते पुरुषस्तमजं नित्यं व्रजामि शरणं हरिं सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदिस्थो भगवान् मङ्गलायतनो हरिः नावस्तेषां जयस्तेषां कुतस्तेषां पराभवः देवरस्यामो हृदयस्थो जनार्दनः आपदामहत्तारं दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीलक्ष्मीनारायणाभ्यां नमः श्रीसीतारामाभ्यां नमः श्रीमहालक्ष्मी गोदा समेत श्री यादगिरि लक्ष्मी नृसिंहस्वामिने नमः। कूर्मादिदशावतारेभ्यो नमः श्रीमनन्दगरुड विश्वक्सेनादि भक्तपरिवारकेभ्यो नमः दिग्वारपालकेभ्यो नमः श्रीकेशवादि चतुर्विंशतिमूर्तिभ्यो नमः पराङ्कुशपरकालयामुनयतिवरादि पूर्वाचार्येभ्यो नमः सर्वेभ्यः श्रीवैष्णवेभ्यो महाभागवतेभ्यो नमः।
इति नमस्कारं कुर्यात् गर्भेश्वासीनो दर्भान्धारयमानः पवित्रपाणिः प्राणानायम्या ॐ पृथिव्याः मेरो पृष्ठऋषिः श्रीकूर्मो देवता सुदलं चन्दः आसने विनियोगः अनन्तासनाय नमः नमस्य परब्रह्मऋषिः परमात्मा देवता दैवी गायत्री छन्दः प्राणायामे